ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कद्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरधो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैर्भवद्युद्धं मतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृता स्वाम्याः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनम् स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितम् तश्चौकञ्चित्सकालं च मुनिना तेन सत्कृतः इत्तश्चेतश्च विचरं तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूरैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्तैर्स्तैरसद्वृत्तैर्दुर्मतः पाल्यते न वा न जाने सप्रधानो मे शूरहस्ती सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्त्यद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्यवशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतश्चान्यश्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यास्ये वैश्यमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच शतं वैश्यः प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्धारैः पुत्ररादाय मे धनम् वनमभ्यागतो दुःखी निरतश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमं मक्षेमं किन्नु साम्प्रतं कथन्ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः।